नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतं यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्य गुरुपादयो सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे मुक्तनियामक भगवन्तस्य जीवभेदक महिमानं ज्ञातवन्तः स्म। अग्रतन मंत्रद्वयेन न प्राणेन इत्युक्तं सर्वजीवनियन्तृत्व गुणक भगवत्माहात्म्यं सदृष्टान्तेन व्यनक्ति वेदपुरुषः। उभौ मंत्रौ 44 अक्षराण्योपेत त्रिष्टुपछन्दोबद्धस्तः। अग्निर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च। वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च। अस्मिन् मंत्रद्वये आत्मैकत्वम् उच्यते इति असत्। आत्मैकत्वस्य अप्रामाणिकत्वात् न तावत् तत्र प्रत्यक्षम्। चेष्टालिंगेन परात्मसिद्धो ततो भेदस्यैव स्वस्मिन् ग्रहणेन तत् एकत्वग्राहि प्रत्यक्ष अभावात् विमतानि शरीराणि देवदत्तस्यैव भोगायतनानि शरीरत्वात् इति अनुमानम्। विमतानि कलत्राणि देवदत्तस्यैव भोगायतनानि कलत्रत्वात् इति उपहासास्पद आभास समान योगक्षेमत्वात् उपेक्ष्यम्। आत्मैकत्ववादिनः आगमश्च अन्यथा व्याख्याता तथा मया उक्त व्याख्यानमेव किं स्वीकरणीयम् इति भावेन अग्नैर्यथैक इति मंत्रद्वयं भाष्ये स्मृति प्रमाणेन व्याख्याति श्रीमदाचार्यः। अग्निः इति अग्नैर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव इति दृष्टान्तस्य वाक्यस्य व्याख्यानम्। अग्नैर्यथैको लोकेषु प्रविष्टन्यो न विद्यते पाकादिकर्ता अथाप्यस्य देवस्य प्रतिरूपकाः रूपं रूपं प्रतीयेते सन्ति अचेतनवह्नयः। अग्निर्यथैको भुवनं प्रविष्टो इति श्रुतिवाक्यस्य व्याख्यानम्। अग्निर्यथैको लोकेषु प्रविष्टः अन्यः न विद्यते पाकादिकर्ता
इति स्मृतिवाक्येन ज्ञायते। अग्नैर्यथैको लोकेषु प्रविष्टः अन्यः न विद्यते पाकादिकर्ता इति। अग्निर्यथैको भुवनं प्रविष्टो। अग्निः देवतारूपः। लोकेषु इत्यनेन भुवनम् इति श्रुतिपदं जात्यैकवचनम् इत्युक्तं भवति। एक इति श्रुतिपदस्य सावधारणत्वम् अभिप्रेत्य अन्यो न विद्यते इत्याह। पाकादिकर्ता इति शेषः अस्ति। अग्नैर्यथैको भुवनं प्रविष्टो। पूर्वोक्त अग्निः एव बभूव इत्यत्र कर्ता इति प्रतीति निवारयन् रूपं रूपं प्रतिरूपो बभूव इत्येतत् व्याख्यानम्। अथापि अस्य देवस्य प्रतिरूपिकाः रूपं रूपं प्रतीयेते सन्ति अचेतनवह्नयः इति। प्रतिरूपकाः प्रतिबिम्बभूताः। श्रुतौ एकवचनप्रयोगो जात्याभिप्रायेण इति बहुवचनप्रयोगः। अतो अस्य श्रुतिवाक्यस्य अग्नैर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव इत्यस्य इदम् अर्थं भवति। यथा यद्यपि अग्निः देवतारूपः एक एव भुवनं लोकं प्रविष्टः सन् पाकादिकर्ता न अन्यः, तथापि अस्य अग्निर्देवस्य रूपं रूपं प्रति अचेतनाग्निः प्रतिरूपः प्रतिबिम्बो बभूव। वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव इति दृष्टान्तश्रुतिवाक्यस्य व्याख्यानम्। एवं देवो वायुरपि धारकोऽन्यो न विद्यते। रूपं रूपं तथा प्यस्य प्रत्यभूत प्रतिरूपकः अचेतन स्पर्शगम्यो योऽयम् इति। वायुर्यथैको भुवनं प्रविष्टो इति दृष्टान्तश्रुतिवाक्यं व्याचष्टे। एवं देवो वायुः अपि धारकः अन्यो न विद्यते इति। एवं शब्दः दृष्टान्तरान्तरत्व ज्ञापकः। यथा इति अनुवर्तते। अपि शब्दः लोकेषु प्रविष्ट इत्यस्य अनुकर्षणार्थम्। वायुः एक एव इति शेषः। एवं देवो वायुः अपि धारकोऽन्यो न विद्यते। वायुर्यथैको भुवनं प्रविष्टो। पूर्वोक्त वायुः एव बभूव इत्यत्र कर्ता इति प्रतीति निवारयन् रूपं रूपं प्रतिरूपो बभूव इति श्रुतिवाक्यस्य व्याख्यानम्। रूपं रूपं तथाप्यस्य प्रत्यभूत प्रतिरूपकः अचेतनः स्पर्शगम्यो योऽयम् इति। स्पर्शगम्यः स्पर्शगुणानुमेयः। रूपरहितं स्पर्शवत् द्रव्यं
स एव वायुः इति भावः। अतो वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव इति श्रुतिवाक्यस्य इदम् अर्थं भवति। यथा यद्यपि वायुः देवतारूपः एक एव भुवनं प्रविष्टः सन् धारकः न अन्यः अस्ति, तथापि वायोः देवस्य रूपं रूपं प्रति अचेतनो वायुः प्रतिरूपो बभूव। वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव। एवं मंत्रद्वयगतं दृष्टान्तवाक्यं व्याख्याय एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च इति दार्ष्टान्तिकश्रुतिवाक्यं व्याचष्टे। एवं जनार्दनः एकः स्वतन्त्रः नान्योऽस्ति सर्वजीवान्तरस्थितः रूपं रूपं प्रतीयस्य प्रतिबिम्बाश्च चेतनाः बाह्याश्च ते ततो नास्य स्वरूपं ते कथंचन अनादि प्रतिबिम्बाश्च बभूवुः ते ह्यनन्तकाः। एकस्तथा सर्वभूतान्तरात्मा इति श्रुतिवाक्यस्य व्याख्यानम् एवं जनार्दनः एकः स्वतन्त्रः न अन्यः अस्ति सर्वजीवान्तरस्थितः इति। जनार्दनः इति विशेष अध्याहारः। एकः इति श्रुतिपदस्य सावधारणत्वम् अभिप्रेत्य आह न अन्यः इति। सर्वभूतान्तरात्मा इति श्रुतिपदस्य अर्थः सर्वजीवान्तरस्थितः इति। एक एव सर्वजीवान्तरस्थित इत्यस्य अर्थलब्धम् अर्थम् आह स्वतन्त्रः इति। बाह्याश्च ते ततो इत्यत्र हेतुकथनार्थम् एतत् इति ज्ञातव्यम्। स्वतन्त्रः एकस्तथा सर्वभूतान्तरात्मा एवं जनार्दनः एकः स्वतन्त्रः न अन्यः अस्ति सर्वजीवान्तरस्थितः। रूपं रूपं प्रतिरूपो इति श्रुतिवाक्यस्य अपेक्षित अध्याहारेण व्याचष्टे रूपं रूपं प्रतीयस्य प्रतिबिम्बाश्च चेतनाः इति। प्रतिरूप इत्यस्य अर्थः प्रतिबिम्बाः इति। प्रतिरूपः अत्र श्रुतिपदस्य इति श्रुतिपदस्य अर्थः प्रतिबिम्बाः इति। बभूवुः इति बभूवुः इति वक्ष्यमाणम् अत्र अपि संबध्यते। एकवचनप्रयोगात् एकस्यैव प्रतिबिम्बत्वम् उच्यते इति शङ्कापरिहाराय बहुवचनप्रयोगः। चेतनाः अस्य जनार्दनस्य रूपं रूपं प्रति प्रतिबिम्बाः बभूवुः इति अन्वयः।
अत्र एका शंका मनसि आयाति, चेतनानां भगवत् प्रतिबिंबत्वे बिंब प्रतिबिंबयोः ऐक्यात् तयोः अभेदः स्यात् इति। इयम् आशंका परिहाराय श्रुतौ बहिश्च इत्युक्तम् इति भावेन भाष्ये व्याचष्टे बाह्याश्च ते ततः इति, ततः जनार्दनात् इति। बाह्याश्च ते चेतनाः जनार्दनात् इति। तदुपरि यं शंका मनसि तिष्ठति एव, विष्णुः विभुत्वात् कथं जीवानां तत् बाह्यत्वम् इति। अतः तद्वाक्यं विशदयति, न अस्य स्वरूपं ते कथञ्चन इति, ते चेतनाः कथञ्चन इति। न अस्य स्वरूपं ते कथञ्चन इति। तदुपरि अन्या एका शंका उद्भावयति, अनादित्वात् जीवस्य कथं प्रतिबिंबो बभूव इत्युक्तिः इति। इयं शंका निवारयन् एकवचनात् एकत्वप्रतीतिं च निवारयन् आह, अनादि प्रतिबिंबाश्च बभूवुः ते ह्यनन्तकाः इति। अनादि प्रतिबिंबाश्च बभूवुः ते ह्यनन्तकाः इति। च शब्दः अपि शब्दार्थः। अनन्तम् अनन्तप्रकारं कं सुखं येषां ते अनन्तकाः। विचित्रस्वभावाः अनन्ताः अपि ते चेतनाः अविचित्रस्य एकस्य एव भगवतः अनादि अनंत प्रतिबिंबाः बभूवुः इत्येतत् श्रुत्यादि प्रसिद्धम् इति ही शब्दार्थः। अनादि प्रतिबिंबाश्च बभूवुः ते अनन्तकाः ही। विचित्र स्वभावाः अनन्ताः अपि ते चेतनाः अविचित्रस्य एकस्य एव भगवतः अनादि अनंत प्रतिबिंबाः बभूवुः इति श्रुत्यादि प्रसिद्धः इति ही शब्दार्थः। सूर्यकान्तर्गत सूर्य प्रतिबिंबस्य अग्निजनकत्वेपि जलगतस्य तत् अभावदर्शनात् बिंबैक्येपि प्रतिबिंबभेदः तद् अवैचित्र्येपि तत् वैचित्र्यम् उपपन्नः इति भावः। किंच एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च इति श्रुतिवाक्यस्य एक एव सर्वभूतान्तरात्मा रूपं रूपं प्रति शरीरं प्रतिरूपाख्यो जीवो बभूव इति परोक्त अन्यथा प्रतीति प्रमाणेन निवारितम् अपि। कर्हिचित् अत्र न प्रमाद्येत इति आशयवान् निवारयन् भाष्ये स्ववाक्येन अपि तद्व्याकरोति। स एक एव सर्वभूतान्तरात्मा तस्य रूपं रूपं प्रतिरूपाख्यो जीवो बभूव। बहिश्च असौ परमात्मनः नितरां भिन्नः परतन्त्रत्वात् इति।
स इति अध्याहारः अत्र बहिः इत्यस्य प्रतिपदं भिन्नः इति भेदाभेदौ तु निवारयितुम् उक्तं नितराम् इति जीवः परमात्मनो भिन्नः इति कुतः इत्यत उक्तं परतन्त्रत्वात् इति अनादि प्रतिबिंबाश्च इत्युक्ते बभूव इति भूतार्थक लिट् प्रत्यय अनुपपत्तेः इत्यतः भाष्ये तत्र प्रयोगं दर्शयति आत्मैव इदमत्र आसीत् आत्मैव इदमग्र आसीत् इत्यादिवत् अनादित्व अपेक्षया इति यथा आत्मा सत्तायाः सार्वकालिकत्वेन आसीत् इति प्रयोग सार्वकालिक व्याख्येयः तथा अत्रापि इति भावः यथा उक्तं प्रयोग एककालीनः सर्वकाले अनुषज्यते ददर्श विष्णुः इत्यादौ नित्य विद्रूपतो हरेः इति अतो एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च इति श्रुतिवाक्यस्य इदम् अर्थं भवति तथा स एक एव सर्वभूतानां जीवानाम् अन्तरात्मा तत् नियामकः तथापि तस्य रूपं रूपं प्रति जीवः प्रतिबिम्बो बभूव तदाह द्वितीयाध्याये तृतीयपादे 49 सूत्रे ओम आभास एव च ओम इति प्रतिबिम्बत्वञ्च तत् अधीनत्वे सति किञ्चित् तत् सदृशत्वम् इति ज्ञेयम् न च बिम्ब प्रतिबिम्बत्वमुक्त्या अभेदः बिम्बस्वरूपात् बहिश्च बहिर्भूतश्च असौ परमात्मनः नितरां भिन्नः इति अग्नैर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च इदानीम् अत्र एव विरमामि उर्वरितविषयम् अग्रे अनुकरिष्यामः श्रीकृष्णार्पणमस्तु।